मे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च कोल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लात्याय च नमः षष्ट्याय च भेन्याय च नमः श्रीगत्याय च प्रभात्याय च नम इरण्याय च प्रपथ्याय च नमः किकंशिलाय च क्षयनाय च नमः कवर्धिने च पुलस्तये च नमो गोष्ठ्याय च नृत्याय च नमः स्तल्प्याय च